मङ्गलश्लोकं वदामः। बालोऽपि यो न्यायनये प्रवेशम् अल्पेन वाञ्छत्यलसश्रुतेन संक्षिप्य युक्तन्विततर्कभाषा प्रकाश्यते तस्य कृते मयेषा। पूर्वतनकक्षायां वयम् आकाशनिरूपणपर्यन्तं दृष्टवन्तः। तन्मध्ये कार्यस्य उत्पत्तिक्रमः, उत्पन्नस्य विनाशः इति विषयः अपि ग्रन्थकारेण दर्शितः। परमाणुसद्भावे किं प्रमाणम् इति परमाणुवादः अपि तत्रैव मध्ये व्याख्यातः अस्ति। तदनन्तरं त्रिणुकस्य महत्त्वम् इति विषयः स्वीकृतः। त्रिणुकमेव किमर्थं स्वीकरणीयम् इति विषयः तत्र आसीत्। तदनन्तरम् आकाशनिरूपणं कृतम्। आकाशनिरूपणानन्तरं कालस्य निरूपणं करणीयमस्ति। कालः इदानीं निरूप्यते। कालोऽपि दिग्विपरीत परत्व अपरत्व अनुमेयः संख्यापरिमाणपृथक्त्वसंयोगविभागवान् एकः नित्यः विभुश्च। कथमस्य दिग्विपरीत परत्व अपरत्व अनुमेयत्वम् उच्यते? सन्निहिते वृद्धे सन्निधानात् अपरत्वार्हे परत्वं प्रतीयते। व्यवहिते यूनि व्यवधानात् परत्वार्हे तद्विपरीतम् अपरत्वम्। तदिदं तत्तद्विपरीतं परत्वम् अपरत्वं च कार्यं तत्कारणस्य दिगादेः आरम्भात् दिगादेः असम्भवात् कालमेव कारणम् अनुमापयति। स च एकोऽपि वर्तमान अतीत भविष्यत् क्रियोपाधिवशात् वर्तमानादिव्यपदेशं भजते। पुरुष एव पच्यादिक्रियोपाधिवशात् पाचकपाठकादिव्यपदेशम् नित्यत्वविभुत्वे चास्य पूर्ववत् इति कालनिरूपणम् इदानीं करोति। कालोऽपि दिग्विपरीत परत्व अपरत्व अनुमेयः इति कालस्य लक्षणं वदति। कालस्य किमपि लक्षणं वक्तव्यं। किं तद् लक्षणम् इत्युक्ते दिग्विपरीत परत्व अपरत्व अनुमेयः। कालस्य किं लक्षणं वक्तुं शक्यते इत्युक्ते तद्वदन्ति दिशः यद् विपरीतम् अस्ति परत्वम् अपरत्वं ततः यः अनुमेयः सः कालः इति। कथम् इति अग्रे अत्रैव निरूपयति। अस्मिन् काले के गुणाः सन्ति इत्युक्ते संख्या अस्ति, परिमाणमस्ति, पृथक्त्वमस्ति, संयोगः अस्ति, विभागश्च अस्ति। एकः नित्यः विभुश्च। कालः एकः, सः नित्यः, कालस्य नाशः इति नास्ति। विभुश्च, सर्वव्यापी अस्ति कालः। तस्य पुनः प्रश्नं स्वीकरोति। दिग्विपरीत इत्युक्तं खलु, किं तत्र इति पृच्छति। अत्र अस्माभिः ज्ञातव्यं परत्वम् अपरत्वम् इति उच्यते अत्र कालस्य विषये। परत्वं नाम यः ज्येष्ठः अस्ति, इदानीं वयसा अस्माकमपेक्षया यदि कश्चन ज्येष्ठः भवति तदा व्यवहारः कर्तुं शक्यते अन्येन जनेन। अयम् अस्मात् परः इति। अपरः इत्यस्यापि तथैव। यदि कश्चन वयसा कनिष्ठः भवति तदा अन्येन प्रयोक्तुं शक्यते अयम् अस्मात् अपरः इति। तदेव वदति। किन्तु एतत् सर्वं यदस्ति परत्वम् अपरत्वं च एतद् दिशः विपरीतम्। दिग्विषयेपि एवं वक्तुं शक्यते वस्तुतः। किन्तु कालस्य लक्षणम् एते किं वदन्ति? दिग्विपरीत परत्व अपरत्व अनुमेयः। तद्विषये अत्र प्रश्नं पृच्छन्ति। कथमस्य दिग्विपरीत परत्व अपरत्व अनुमेयत्वम् इति पृच्छति प्रश्नं। दिग्विपरीत इति कथम् इति। तदा सः उत्तरं वदति। उच्यते सन्निहिते वृद्धे यदा कश्चन वृत्तः समीपे अस्ति, सन्निहिते वृद्धे सन्निधानात् अपरत्वार्हे परत्वं प्रतीयते। इदानीं सः वस्तुतः किं वक्तव्यं तस्य विषये? अपरत्वं तस्य वक्तव्यं। तथा किम् उच्यते? परत्वं प्रतीयते। वस्तुतः सः वृद्धः सन्निहितः अस्ति। सन्निहितः इत्यतः सः अपरः इति वक्तव्यं। कया दृष्ट्या? दिशः दृष्ट्या। दिशः दृष्ट्या सः समीपे अस्ति इत्यतः अपरः इति वक्तव्यं। किन्तु वस्तुतः अस्माभिः किम् उच्यते तदा? सः ज्येष्ठः अस्ति इत्यतः
सः अस्माकं परः इत्युच्यते। तथैव यूनि व्यवहिते कश्चन युवा अस्माकं समीपे अस्ति, सः समीपे अस्ति इत्यतः वस्तुतः सः किम् इति वक्तव्यः, अपरत्वं तस्य वक्तव्यं, किन्तु अस्माभिः किम् उच्यते, यदा समीपे सः अस्ति सः परः इति अस्माभिः उच्यते। अतः एतादृशं यद् विपरीतम् अस्माकमस्ति, दिग्विपरीतं यदस्ति तदिदं तत्तद्विपरीतं परत्वम् अपरत्वं च कार्यं तत् कारणस्य दिगादेः असम्भवात्। एतादृशं परत्वम् अपरत्वं दिशः न सम्भवति। तस्य कारणं किमस्ति? कालः एव कारणम्। अतः कालमेव कारणम् अनुमापयति। स च एकोऽपि। वस्तुतः कालः एक एव। सः परः अपरः इत्यादि कालस्य विषये वस्तुतः वक्तुं न शक्यते। किन्तु वर्तमान अतीत भविष्यत् क्रिया उपाधिवशात् वर्तमानकालः भूतकालः भविष्यत्कालः इति व्यपदेशं भजते इति नाम अस्ति। वस्तुतः कालः एक एव। किम् उदाहरणम् एतस्य इत्युक्ते उदाहरणं दर्शयति। पुरुष इव पच्यादिक्रियाउपाधि वशात् पाचकपाठकः इति व्यपदेशः। कश्चन पुरुषः अस्ति, सः कदाचित् पाकं करोति। पाकं यदा करोति तं पाचकः इति वदामः, यदा पठति तदा पाठकः इति वदामः इत्यादि व्यपदेशः यथा अस्ति तथैव कालस्यापि एकः एव कालः चेदपि वर्तमान अतीत भविष्यत् क्रिया उपाधिवशात् वयं वर्तमानकालः भूतकालः भविष्यत्कालः इति कालं वदामः इति तात्पर्यम्। नित्यत्व विभुत्वे च अस्य पूर्ववत्। नित्यत्वं विभुत्वं यथा पूर्वमुक्तं कालविषयेपि तथैव ज्ञातव्यम्। कालः नित्यः विभुश्च इति कालनिरूपणम् अत्र क्रियते। कालनिरूपणानन्तरं दिशानिरूपणं करोति। कालविपरीत परत्व अपरत्वोन्मीय अधिक। अत्रापि लक्षणं पूर्वं यथा उक्तं तथैव लक्षणं स्वीकरोति। कालविपरीत परत्व अपरत्व अनुमेयत्वम् इति। यथा अत्र उक्तम्, इदानीं पूर्वतन उदाहरणे अस्माभिः दृष्टम्, अयम् इदानीं कश्चन वयसा अस्माकम् अपेक्षया ज्येष्ठः अस्ति चेत् वयम् अयमस्मात् परः इति वदामः। तथैव यदि कनिष्ठः अस्ति अयमस्मात् अपरः इति उदाहरणं स्वीकृतम्। अत्र दिशः विषयेपि तथैव वक्तुं शक्यते। तदेव सः वदति, कालविपरीत परत्व अपरत्व अनुमेयादिक एका नित्या विभ्युच। यदि आहत्य पश्यामः, दिक् इति केवलम् अस्माकं व्यवहारः एव। वस्तुतः दिक् इति समग्रस्य केवलं वयम् अस्माकं व्यवहारार्थं पूर्वपश्चिम इति व्यवहारं कुर्मः। तदेव सः वदति, कालविपरीत परत्व अपरत्व अनुमेया दिक् एका नित्या विभ्युच। दिक् इति सा एका एव। अत्र भेदः सर्वम् अस्माकं व्यवहारकृतः एव भेदः। नित्या विभ्वीच, विभुः विभ्वी इति स्त्रीलिङ्गम् सर्वत्र अस्ति इत्यतः। के गुणाः सन्ति? दिशि संख्या, परिमाणं, पृथक्त्वं, संयोगः, विभागः इति एते गुणाः सन्ति। पूर्वादिप्रत्ययः अनुमीया। दिशः अनुमानं कथं क्रियते इति प्रश्ने सति सः वदति, पूर्वादिप्रत्ययः, पूर्वं पूर्वादिक पश्चिमादिक इति यः व्यवहारः अस्ति, प्रत्ययः अस्ति, ज्ञानमस्ति, तैः अनुमेया, अनुमातुं शक्यते दिक् अस्ति इति। तेषाम् अन्यनिमित्त असम्भवात्। एतेषां पदानाम् अन्यत् किमपि निमित्तं न सम्भवति। पूर्व पश्चिम उत्तर दक्षिण इत्येतेषाम्। पूर्वस्मिन् पश्चिमे वा देशे स्थितस्य वस्तुनः तादवस्थ्यात्। पूर्वस्मिन् देशे कश्चन अस्ति, पश्चिमे देशे कश्चन अस्ति इति स्थितस्य वस्तुनः किञ्चित् वस्तु अस्ति, तस्य तादवस्थ्यात् तत्रैव तिष्ठति, तदवस्था इति। तत्र सा च एकापि। दिक् वस्तुतः एका एव। तथापि सवितुः सूर्यस्य तत्तद्देश संयोग उपाधिवशात्
सूर्यः यदा एकैकस्मिन् प्रदेशे भवति तदनुसारं तत्तद्देशसंयोग उपाधिवशात् प्राच्यादिसंज्ञां लभते। सूर्यस्य अनुसारं वयं प्राची प्रतीचि पूर्वपश्चिम इति व्यवहारं कुर्मः। अत्र न्यायसिद्धान्तमुक्तावली इति ग्रन्थे अयं श्लोकः दर्शितः। जन्यानां जनकः कालः जगताम् आश्रयो मतः परत्व अपरत्वधी हेतुः क्षणादिः स्यादुपाधितः दोरान्तिकादिधी हेतुः एका नित्या दिगुच्यते उपाधिभेदादेकापि प्राच्यादिव्यपदेशभाक् इति स्पष्टतया श्लोकरूपेण तत्र विश्वनाथन्यायपञ्चान्यनेन मुक्तावली ग्रन्थे सिद्धान्तमुक्तावली ग्रन्थे एते श्लोकाः दर्शिताः। तदनन्तरम् आत्मनः निरूपणं कर्तुं विषयम् उपस्थापयति, किन्तु आत्मा तु पूर्वमेव निरूपितः। स च उक्त एव। आत्मत्वसामान्यवान् आत्मा, आत्मत्वजातिः यस्मिन् अस्ति स एव आत्मा। सुखदुःखादिवैचित्र्यात् प्रतिशरीरं भिन्नः। सुखं दुःखम् इति एकैकस्मिन् भिन्नमेव भवति, अतः प्रतिशरीरं भिन्नः अस्ति आत्मा। स च उक्त एव। आत्मनः निरूपणं पूर्वं कृतमेव अस्ति। तस्य सामान्यगुणाः पञ्च। आत्मनः पञ्च सामान्यगुणाः, बुद्ध्यादयः नव विशेषगुणाः। नित्यत्वविभुत्वे पूर्ववत्। नित्यत्वं विभुत्वं च पूर्वं यथा उक्तं तद्वदेव स्वीकरणीयम्। तदनन्तरं मनसः निरूपणं करोति। मनस्त्व अभिसम्बन्धवत् मनः। मनस्त्वस्य यत्र सम्बन्धः अस्ति तदेव मनः। तच्च मनः अणु, आत्मसंयोगी, अन्तरिन्द्रियं, सुखाद्युपलब्धिकारणं, नित्यं च इति मनसः एतावन्तः विषयाः अत्र उक्ताः। मनः अणु न दृश्यते, तद्मनः आत्मसंयोगी, आत्मनः सह संयुक्तं भवति। अन्तरिन्द्रियं, बहिरिन्द्रियं न मनः, अन्तरिन्द्रियं, सुखादि उपलब्धिकारणं, नित्यं च, नित्यं मनः। संख्यादि अष्टगुणवत्, संख्या पृथक्तु संयोग इति ये अष्टगुणाः सन्ति तद्वत् मनः। तत्संयोगेन बाह्येन्द्रियम् अर्थग्राहकम्। मनसः संयोगेन बाह्येन्द्रियम् अस्मान् अर्थं ग्राहयति। पूर्वं पठितमेव अस्ति अस्माभिः, आत्मा मनसा संयुज्यते मन इन्द्रियेण इन्द्रियमर्थेन इति तदत्र स्मरणीयम्। अत एव सर्वोपलब्धिसाधनम्। अत एव इन्द्रिय अर्थग्राहकत्वादेव बाह्येन्द्रियेण यथा अर्थं गृह्णाति तथा मनसा सर्वं ज्ञायते इति अस्माकम् अनुभवः। अत एव सर्वोपलब्धिसाधनम्, सर्वमपि ज्ञानमस्माभिः प्राप्तुं शक्यते। तच्च न प्रत्यक्षम्। मनः न प्रत्यक्षगोचरम्, अपि तु अनुमानगम्यम्। अनुमानं क्रियते नैयायिकैः मनसः साधनार्थं। सुखादि उपलब्धयः चक्षुरादि व्यतिरिक्त करणसाध्याः असत्स्वपि चक्षुरादिषु जायमानत्वात्। यथा कुठारं विना उत्पद्यमाना पचनक्रिया तदतिरिक्त वन्यादि करणसाध्या यच्च करणं तन्मनः तच्च अनुपरिमाणम् इति द्रव्यनिरूपणम् एतावता समापयति। ते मनसः निमित्तम् अनुमानं कुर्वन्ति। तथा हि किम् अनुमानं? सुखादि उपलब्धयः, सुखदुःखादि उपलब्धिः अस्ति, सा उपलब्धिः चक्षुरादि अतिरिक्तकरणसाध्याः उपलब्धयः। चक्षुरादि अतिरिक्त, चक्षुरादि इन्द्रियाणि यानि सन्ति तदपेक्षया अतिरिक्तकरणसाध्याः। अतिरिक्तं किमपि करणमस्ति कुत्र? सुखादि उपलब्धि साधने अथवा सुखादि उपलब्धौ। कथं तत्र एवं भवन्तः वदन्ति अनुमानं कथमेवं कुर्वन्ति इत्युक्ते, असत्स्वपि चक्षुरादिषु, यस्य कस्यापि चक्षुरिन्द्रियं नास्ति चेदपि सुखदुःखादि सा उपलब्धि कस्यचित् जायते एव, तदस्माकम् अनुभवसिद्धं जायमानत्वात्। यथा कुठारं विना उत्पद्यमाना पचनक्रिया, पचनक्रियायां कुठारस्य उपयोगः नास्ति। कुठारस्य उपयोगः नास्ति चेदपि पचनक्रिया जाता, तदतिरिक्तवन्यादिकरणसाध्या। तदतिरिक्तवह्निः पाकं प्रति कारणमस्ति। अतः अत्रापि
चक्षुरादि इन्द्रियं विनापि सुखं दुःखं च अनुभूयमानम् अस्ति। अतः तस्य कारणं किमपि अतिरिक्तं स्यादेव। तच्च कारणं मनः। अतः मनः एवं सिद्ध्यति नैयायिकानां मते। तच्च अणुपरिमाणं। मनः तु अणुपरिमाणम् अतीन्द्रियत्वात्। इत्येवं द्रव्याणि उक्तानि। द्रव्यनिरूपणं एतावता समापितम्। तदनन्तरं गुणनिरूपणं करोति। वस्तुतः गुणाः आदावेव वक्तव्याः। अत्र तर्कभाषा ग्रन्थे इदानीं गुणाः निरूप्यन्ते। एकैकशः गुणान् निरूपयति अग्रे। आदौ गुणानां नामानि उच्यन्ते, अथ गुणाः उच्यन्ते। अत्र कोऽपि अक्षरदोषः अस्ति। सामान्यवानसमवायि कारणम् अस्पन्दात्मा गुणः इति कोऽपि दोषः अस्ति, दृष्ट्वा वदामि। स च द्रव्याश्रितः। गुणः द्रव्याश्रितः, अत्रापि दोषः अस्ति। के ते गुणाः? रूपरसगन्धस्पर्शसङ्ख्यापरिमाण पृथक्त्व संयोग विभाग परत्व अपरत्व गुरुत्व द्रवत्व स्नेह शब्द बुद्धि सुख दुःख इच्छा द्वेष प्रयत्न धर्माधर्म संस्कार भेदात् चतुर्विंशतिरेव। 24 गुणाः इति वयं जानीमः। रूपं, रसः, गन्धः, स्पर्शः, संख्या, परिमाणं, पृथक्त्वं, संयोगः, विभागः, परत्वम्, अपरत्वं, गुरुत्वं, द्रवत्वं, स्नेहः, शब्दः, बुद्धिः, सुखं, दुःखं, इच्छा, द्वेषः, प्रयत्नः, धर्मः, अधर्मः, संस्कारः इति एते 24 गुणाः ते अस्माभिः ज्ञाताः एव। एकैकस्य गुणस्य विषये इदानीं विशेषेण निरूपणं करोति। रूपम् इति प्रथमं गुणं सः स्वीकरोति। तत्र रूपं चक्षुर्मात्रग्राह्यो विशेषगुणः। तत्रापि मुद्रणदोषः अस्ति। पृथिव्यादि त्रयवृत्ति। तच्च शुक्लादि अनेक प्रकारकं पाकजम् अनित्यञ्च पृथिव्याम् आप्यं तैजसञ्च परमाणुः नित्यं कार्येषु अनित्यं शुक्लभास्वरम् अपाकजं तेजसि तदेव अभास्वरम् अप्सु। तत्र रूपम् इति रूपस्य निरूपणं सः इदानीं करोति। रूपं नाम वर्णः इति वयं सर्वे जानीमः। तत्र रूपम् इति यः गुणः अस्ति सः चक्षुर्मात्रग्राह्यः। वर्णः अस्माभिः चक्षुषा एव गृह्यते, वयं सर्वे जानीमः। सः विशेषगुणः। एतद् यद् रूपमस्ति सः विशेषगुणः इति वदन्ति। पृथिव्यादि त्रयवृत्ति। पृथिवी अप् तेजः इति त्रिषु एव रूपं भवति। अन्यत्र कुत्रापि रूपम् इति न भवति, वर्णः कुत्रापि न भवति। तच्च शुक्लादि अनेक प्रकारकं रूपं बहुविधं वयं जानीमः। शुक्ल नील पीत रक्त इति बहुविधं रूपम् अस्ति। अनेक प्रकारकं पाकजम् अनित्यं च पृथिव्यां यद् रूपं भवति तत् पाकजं, पाकेन जायते। पाकः नाम तेजस्संयोगः इति वयं जानीमः। यथा घटं वयं बहु उष्णीकुर्मः, घटस्य वर्णः परिवर्तते। तत्र घटे पाकः जातः, अतः तत् घटे विद्यमानं रूपम् अथवा पृथिव्यां विद्यमानं रूपम् अनित्यं, पाकजम् अनित्यं च पृथिव्याम्। आप्यं तैजसञ्च, जले विद्यमानं तेजसि विद्यमानं यद् रूपं परमाणुरूपं यदस्ति तद् नित्यमेव। कार्येषु अनित्यं, कार्यरूपं यदस्ति तत्र अनित्यं, तत् स्पष्टमेव अस्ति। शुक्लभास्वरम् अपाकजं तेजसि, तेजसि यद् रूपमस्ति भास्वरशुक्लं, शैनिंग व्हाइट इति आङ्ग्लभाषया उच्यते। अपाकजं, तेजसि यद् रूपमस्ति तत् पाकजं न, पाकेन जातं न, किन्तु शुक्लभास्वरं तेजसि अस्ति। तदेव जले तदेव अभास्वरशुक्लं, शुक्लरूपमस्ति किन्तु अभास्वरं, तस्य
प्रकाशगुणः तावान् नास्ति, तत् अभास्वरम्, तदेव अभास्वरम् अप्सु इति रूपस्य निरूपणं कृत्वा इदानीं रसनिरूपणं करोति। रसः रसनेन्द्रियग्राह्यः विशेषगुणः। पृथिवी जलवर्तिः, तत्र पृथिव्यां मधुरादिषट्प्रकारकः मधुर आम्ल लवण कटुकषाय तिक्तभेदात् पाकजश्च। अप्सु मधुरः अपाकजः नित्यः अनित्यश्च। नित्यः परमाणुभूतासु अप्सु, कार्यभूतासु अनित्यः। रसस्य विषये निरूपणं करोति। रसः कीदृशः? रसः रसनेन्द्रियग्राह्यः विशेषगुणः। रसः अस्माकं प्रसिद्धः एव अस्ति। कः सः रसः? मधुरम्, आम्लं, लवणं, कटुः, कषायः इति एते षड्रसाः अस्माकं प्रसिद्धाः एव, अस्माभिः ज्ञाताः। अयं रसः रसनेन्द्रियग्राह्यः, रसनेन्द्रियेण ग्राह्यः अयं रसः इति विशेषगुणः। केवलं गुणः न, विशेषगुणः। पृथिवी जलवृत्तिः, अयं रसः कुत्र अस्ति? पृथिव्याम् अस्ति, जलेपि अस्ति। अयं विशेषगुणः। पृथिवी जलवृत्तिः। तत्र पृथिव्याम् अयं रसः कुत्र कुत्र अस्ति? कति प्रकारः इत्युक्ते मधुरादि षट्प्रकारः। मधुर आम्ल लवण कटु कषाय तिक्तभेदात् षड्विधः रसः। पाकजश्च, पाकेन एव जायते। मधुरं वा आम्लं वा लवणं वा कटुः वा कषायं वा एतत् सर्वमपि पाकेन जायते। कुत्र? पृथिव्याम्। अप्सु यः रसः अस्ति, जले यः रसः अस्ति, सः मधुरः रसः। केवलं मधुरः रसः एव जले अस्ति। अत एव वयं यदा जलं पिबामः, गङ्गाजलं यदा पिबामः, मधुरं जलम् इति अस्माकं प्रतीतिर्जायते। अपाकजः, सः मधुररसः पाकेन जातः न। नित्यः अनित्यश्च, यथा पूर्वम् उक्तं नित्यत्वम् अनित्यत्वं च उभयमस्ति। नित्यः कः? परमाणुरूपः। परमाणुभूतासु अप्सु अस्ति, कार्यभूतासु अनित्यः इति स्पष्टमेव अस्ति। नाम जलपरमाणु अथवा पृथ्वी परमाणु यदस्ति, यः रसः अस्ति, सः नित्यः, अन्यत्र सर्वत्र अनित्यः इति अस्माभिः ज्ञातव्यम्। तदनन्तरं गन्धनिरूपणं करोति। गन्धः तु अस्माभिः सर्वैः आघ्रायते। गन्धः घ्राणग्राह्यः विशेषगुणः। गन्धः अस्माभिः घ्राणेन्द्रियेण गृह्यते, घ्राणग्राह्यः, सः विशेषगुणः। पृथिवी मात्रवृत्तिः। गन्धः कुत्र अस्ति? पृथिव्यामेव। अत एव पृथिवी निरूपणावसरे गन्धवती पृथिवी इत्येव तर्कसङ्ग्रहे अस्माभिः पठितम्। अनित्य एव, सः गन्धः तु अनित्य एव। सः द्विविधः, गन्धः द्विविधः एव, सुरभिः असुरभिश्च, सुगन्धः दुर्गन्धः। जलादौ गन्धप्रतिभानं संयुक्तसमवायेन द्रष्टव्यम्। जले कदाचित् गन्धः अस्माभिः गृह्यते खलु इति केचन पृच्छेयुः। यथा विवाहादिकार्यक्रमेषु सुगन्धद्रव्यस्य यदा सेचनं क्रियते, तत्र गन्धः अस्माभिः भाति खलु। तत्र गन्धः कुतः? भवन्तः वदन्ति गन्धः पृथिव्याः तत्र इत्युक्ते, जलादौ गन्धप्रतिभानं तु संयुक्तसमवायेन द्रष्टव्यम्। तत्र पृथिवी अंशाः भवन्ति, तेषां संयोगः जातः अस्ति तत्र, अतः संयुक्तसमवायेन जले गन्धः अस्ति इति अस्माकं भानं भवति। वस्तुतः गन्धः जलस्य गुणः न इति अस्माभिः ज्ञातव्यम्। स्पर्शः, स्पर्शनिरूपणं करोति। स्पर्शः त्वगिन्द्रियमात्रग्राह्य विशेषगुणः, पृथिव्यादिचतुष्टय वृत्तिः। स्पर्शः इति यः गुणः अस्ति, सः त्वगिन्द्रियमात्रग्राह्यः। स्पर्शः कथम् अस्माभिः अनुभूयते?
त्वगिन्द्रियेण एव अनुभूयते न तु अन्येन इन्द्रियेण। त्वगिन्द्रियमात्रग्राह्यः गुणः। पृथिव्यादिचतुष्टय वृत्तिः। पृथिवी अप् तेजः वायुः इति चतुष्टये अयं स्पर्श इति विशेषगुणः अस्ति। सः त्रिविधः। स्पर्शः त्रिविधः। शीतस्पर्शः, उष्णस्पर्शः, अनुष्णाशीतस्पर्शश्च। तदेव वदति। सः त्रिविधः। शीत उष्ण अनुष्णाशीतस्पर्शभेदात्। कुत्र अस्ति त्रिविधः स्पर्शः इत्युक्ते शीतस्पर्शः, उष्णस्पर्शः, अनुष्णाशीतस्पर्शः इति यः त्रिविधः अस्ति सः शीतः पयसि, उष्णः तेजसि, अनुष्णाशीतः पृथिवी वायोः। शीतस्पर्शः यः अस्ति सः पयसि जले, उष्णः तेजसि, तेजसः उष्णस्पर्शः, अनुष्णाशीतः पृथिवी वायोः, अनुष्ण अशीतः पृथिव्यां वायोश्च। यदा अतः वयं जलं स्पृशामः शीतलं जलम् इति अस्माकं भानं भवति। अतः शीतस्पर्शः जलस्यैव गुणः। उष्णस्पर्शः तेजः यदा वयं स्पृशामः अग्निं वा अन्यं किमपि यदा स्पृशामः तेजस्सम्बद्धम् उष्णः इति अस्माकं भानं भवति। अतः उष्णस्पर्शः तेजसः। तदितरः यः अस्ति अनुष्णाशीतः पृथिव्यां वा वायुं वा सः अनुष्णाशीतस्पर्शः अस्माभिः अनुभूयते। स च स्पर्शः पृथिव्यां पाकजः। पृथिव्याम् उत्पन्नः चेत् सः पाकजः, वायौ चेत् अपाकजः। पृथिवी मात्रे हि अनित्यः। पृथिव्यां विद्यमानः स्पर्शः अनित्यः। आप्य तैजस वायवीय परमाणुषु नित्यः। जले तैजसि वायु परमाणुषु यः अस्ति स्पर्शः सः नित्यः, कार्येषु अनित्यः। एते रूपादयः चत्वारः महत्व एकत्व महत्व एकार्थ समवेतत्वे सति उद्भूता एव प्रत्यक्षाः। एते चत्वारः ये उक्ताः रूपं रसः गन्धः स्पर्शः इति रूपादयः चत्वारः, तेषु यदा महत्वं भवति महत्वैकार्थ समवेतत्वे सति उद्भूता एव प्रत्यक्षाः। ते उद्भूताः एव प्रत्यक्षं जनयन्ति इति रूपरसगन्धस्पर्श इति चतुर्णां निरूपणं कृतम्। संख्यां निरूपयति इदानीं। संख्या तु अस्माभिः प्रसिद्धा ज्ञाता एव, एकं द्वयम् इत्यादि। संख्या एकत्वादि व्यवहार हेतु सामान्य गुणः, एकत्वादि परार्थपर्यन्त। तत्र एकत्वं द्विविधं, नित्य अनित्य भेदात्। नित्यगतं नित्यं, कार्यगतम् अनित्यं। स्वाश्रय समवायि कारणत्व कारण एकत्व जन्यञ्च। द्वित्वादि अनित्यमेव। तच्च द्वयोः पिण्डयोः इदमेकम् इदमेकमिति अपेक्षा बुद्ध्या जन्यन्ते। तच्च तत्र पिण्डः समवायि कारणे, तत्र पिण्डौ समवायि कारणे, पिण्डयोः एकत्वे असमवायि कारणे, अपेक्षा बुद्धिः निमित्त कारणम्। अपेक्षा बुद्धि नाशादेव द्वित्वनाशः, एवं त्रित्वाद् व्युत्पत्तिः। अत्र न्यायशास्त्रीयां प्रक्रियां किञ्चित् वदन्ति। संख्या तु अस्माभिः ज्ञाता एव प्रसिद्धा। एकत्वादि व्यवहार हेतुः, एकं द्वयम् इति व्यवहारस्य यः हेतुः सा एव संख्या, यः हेतुः। तत्र सः सामान्यगुणः, संख्या इति सामान्यगुणः। एकत्वादि परार्थपर्यन्त, एकं दश शतम् इति परार्थपर्यन्तम् अस्माकं संख्याव्यवहारः अस्ति, वयं सर्वे जानीमः एव। सा सर्वापि संख्या इति उच्यते। संख्यायाः लक्षणम् उक्तम्। तत्र एकत्वं द्विविधम्। एकत्वम् इति या संख्या अस्ति प्रथमसंख्या, तद् द्विविधमिति सा कथयति। नित्य अनित्यं, नित्य अनित्यभेदात्। नित्यगतं नित्यं, संख्या द्विविधा उक्ता, नित्या अनित्या च। यद् नित्यगतं नित्यसंख्या या अस्ति तद् नित्यमेव। कार्यगतम् अनित्यं, स्वाश्रयसमवायिकारण एकत्वजन्यं च। तत्र ये नित्यपदार्थाः सन्ति, नित्यपदार्थेषु विद्यमाना या संख्या अस्ति नित्यगतं, नित्यपदार्थे विद्यमानं नित्यमेव, सा संख्यापि नित्या। कार्यगतम् अनित्यं, ये अनित्यपदार्थाः सन्ति तेषु विद्यमाना संख्या अपि अनित्या।
स्वाश्रय समवायि कारण एकत्वजन्यं च। स्वाश्रयः यः अस्ति नाम यः पदार्थः अस्ति तत्र समवायिकारणं यदस्ति तद् एकत्वं, तस्मात् जायते एषा संख्या इति ते वदन्ति। द्वित्वादि अनित्यमेव, द्वित्वम् इत्यादिकं सर्वम् अनित्यमेव। कथम् अनित्यम् इत्युक्ते अत्र तच्च द्वित्वं नाम किं भवेत्, तत्र द्वयं भवेत्। द्वयमिति कथं बुद्धिः जायते इत्युक्ते नैयायिकः वदति तच्च द्वयोः पिण्डयोः वस्तुद्वयमस्ति, इदमेकम् इदमेकम् इति अपेक्षा बुद्धिः जायते। वस्तुद्वयमस्ति, तत्र अस्माकं बुद्धिः कथं जायते, इदमेकम् इदमेकम् इति अपेक्षा बुद्ध्या अत्र द्वयम् इति अस्माकं प्रतीतिः जायते। अत्र समवायिकारणं किम् इति ते चिन्तयन्ति। अत्र पिण्डौ समवायिकारणं, वस्तुद्वयं यदस्ति, यद् वस्तुद्वयं तत्र तद्यत् वस्तुद्वयमस्ति तदेव समवायिकारणं, समवायिकारणे कारणद्वयम् इति ते स्वीकुर्वन्ति। असमवायिकारणं किम् इत्युक्ते पिण्डयोः एकत्वम्, एकस्मिन् वस्तुनि एकत्वमस्ति, अन्यस्मिन् वस्तुनिपि एकत्वमस्ति, तद्द्वयं यदस्ति एकत्वद्वयं तद् असमवायिकारणं, नाम असमवायिकारणे कारणद्वयमस्ति। अपेक्षा बुद्धिः निमित्तकारणम्, एतदेकम् इदमेकम् इदमेकम् इति अपेक्षा बुद्धिः अस्माकं भवति तदेव निमित्तकारणम्। तर्हि द्वित्वनाशः कथं भवति इत्युक्ते अपेक्षा बुद्धिनाशादेव द्वित्वनाशः। अपेक्षा बुद्धिः अस्माकं यदा नश्यति तदा द्वित्वमपि नश्यति। एवं त्रित्वाद् उत्पत्तिः, तथैव त्रित्वम् उत्पद्यते। त्रयाणां पिण्डानां त्रयाणां वस्तूनाम् इदमेकम् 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 इति अपेक्षा बुद्ध्या त्रित्वम् उत्पद्यते इति नैयायिकानां प्रक्रिया। संख्याविषये एषा प्रक्रिया नैयायिकानाम् उक्ता। तदनन्तरं पृथक्त्वं वदति। पृथक्त्वम् अस्माभिः सर्वैः ज्ञातं। तत्र केवलं न्यायमते एकैकः गुणः इति उक्तः, एकैकत्रापि विशिष्य वक्तव्यं बहु किमपि न भवति, सामान्यतः वयं जानीमः एव। पृथक्त्वम् इदमस्मात् पृथक् इति यद् वयं व्यवहारं कुर्मः, एतदस्मात् भिन्नम् इति कः तत्र गुणः अस्ति इत्युक्ते पृथक्त्वम् इति गुणः इति नैयायिकाः वदन्ति। पृथक्त्वं पृथक् व्यवहारहेतु, अयमस्मात् पृथक् इति यः व्यवहारः अस्ति तादृशव्यवहारस्य कारणं कः इत्युक्ते पृथक्त्वम् इति कश्चन गुणः इति नैयायिकाः वदन्ति। तद्विधम् एकपृथक्त्वं द्विपृथक्त्वादिकं च। पृथक्त्वविषयेपि पुनः विभागं कुर्वन्ति, एकपृथक्त्वम् इति द्विपृथक्त्वम् इति। तत्र आद्यं नित्याश्रितं नित्यं, प्रथमं यदस्ति एकपृथक्त्वम् इति नित्यपदार्थेषु वर्तते, नित्याश्रितं नित्यम्, अनित्याश्रितम् अनित्यम्, द्विपृथक्त्वादिकं तु अनित्यमेव। द्विपृथक्त्वम् इति यदुक्तं तत् सर्वदापि अनित्यमेव। तत्र केवलं नैयायिकानां प्रक्रियानिमित्तम् एवम् अङ्गीक्रियते, वस्तुतः सर्वं समानमेव। अग्रिमः संयोगः। संयोगः इति गुणः। संयोगः संयुक्तव्यवहारहेतुः। हस्तपुस्तकसंयोगः अस्ति इति वयं वदामः। किं तत्र कारणं कः, किं कारणं संयोगस्य इत्युक्ते संयुक्तव्यवहारहेतुः। यदि द्वयोः वस्तुनोः संयोगः, यदि संयुक्तत्वम् अस्ति, तादृशव्यवहारहेतुः कः अस्ति इत्युक्ते संयोगः इति गुणः। संयोगः अपि बहुविधः, त्रिविधः इति कथयन्ति अग्रे। संयोगः संयुक्तव्यवहारहेतुः। द्व्याश्रयः, सः संयोगः सर्वदापि द्विष्टः एव भवति। संयोगः उभयत्र भवेत् इति अस्माकं ज्ञानं, प्रत्यक्षतः एव अस्माभिः ज्ञायते। अव्याप्यवृत्तिश्च। अव्याप्यवृत्ति इति विषये अग्रे अहं वदामि। द्व्याश्रयः संयोगः द्विष्टः इति जानीमः, उभयत्र भवति संयोगः वस्तुद्वये। त्रिविधः संयोगः, त्रिविधः अन्यतरकर्मजः, उभयकर्मजः, संयोगश्च। संयोगः अपि त्रिविधः इति नैयायिकाः वदन्ति। अन्यतरकर्मजः,
वस्तुद्वयं यदा भवति कुत्रचित् एकस्मिन् वस्तुनि यदि क्रिया जायते तदापि संयोगः भवति। उभयत्र यदा क्रिया जायते तदापि संयोगः भवति। संयोगः यदा भवति संयोगेनापि अन्या क्रिया पुनः संयोगः भवति इति संयोगः त्रिविधः इति वदन्ति। तत्र उदाहरणं वदन्ति। तत्र अन्यतरकर्मजो यथा अन्यतरकर्म इत्यस्य उदाहरणं वदन्ति। अन्यतरकर्मात् जातः संयोगः इत्यस्य उदाहरणम्। अन्यतरकर्मजः कर्मात् जातः संयोगः अन्यतरकर्मात्। तत्र अन्यतरकर्मजो यथा क्रियावता श्येनेन निष्क्रियस्य स्थाणोः संयोगः। श्येनः इति पक्षी प्रसिद्धः पक्षी अस्ति श्येनः। तत्र क्रियावता श्येनेन सः यदा पक्षी अन्यस्य वस्तुनः समीपं गच्छति निष्क्रियस्य वस्तुनः समीपं तदा निष्क्रियस्य स्थाणोः संयोगः। वृक्षस्य उपरि श्येनः उपविशति तदा श्येने क्रिया जाता तथा किन्तु निष्क्रियः स्थाणुः पुरतः अस्ति। तयोः संयोगः जातः अन्यतरकर्मजः। एकस्मिन्नेव क्रिया आसीत् तथापि संयोगः जातः अन्यतरकर्मजः। वस्तुद्वये कस्यापि एकस्य क्रिया यदा जायते तदा संयोगः जायते। श्येनपक्षी स्थाणु उपविष्टा तदा क्रिया जाता। तथैव विभूनां मूर्तैः संयोगो वा। मूर्तपदार्थाः ये सन्ति तेषां विभुपदार्थानां यदा संयोगः भवति तदापि अन्यतरकर्मज संयोगः इति वक्तुं शक्यते। उभयकर्मजः एतत् उदाहरणं बहु सम्यक् अस्ति। सक्रिययोः मल्लयोः संयोगः। मल्लौ उभौ युद्धार्थं यदा सन्नद्धौ भवतः अथवा युद्धं यदा कुरुतः सक्रिययोः क्रियासहितौ मल्लौ यदा युद्धं कुरुतः अथवा यदा युद्धार्थं सिद्धौ भवतः तदा यः संयोगः भवति सः उभयकर्मजः संयोगः। तथैव संयोगजः केवलसंयोगजः संयोगः इति यथा यदुक्तं तस्य वदति उदाहरणं। यथा कारण अकारणसंयोगात् कार्य अकार्यसंयोगः। यथा हस्ततरुसंयोगेन कायतरुसंयोगः। एकस्मात् एका क्रिया अस्ति तस्मात् अन्या क्रिया यदा उत्पन्ना सः संयोगजः संयोगः। यथा हस्ततरुसंयोगेन हस्तस्य वृक्षस्य संयोगः जातः तदनन्तरं शरीरस्य तरो संयोगः जातः शरीरस्य वृक्षस्य संयोगः। नाम एकसंयोगः अन्यं संयोगं यदा जनयति तदा सः संयोगजः संयोगः इति न्यायमतम्। सः संयोगजसंयोगः कारण अकारणसंयोगात् कारणस्य संयोगः अकारणस्य संयोगः कार्यस्य संयोगः अकार्यस्य संयोगः इत्येवम् उदाहरणरूपेण अत्र दर्शितः। तथैव विभागः। संयोगः अस्ति चेत् विभागः अवश्यं भवत्येव। विभागः विभक्तप्रत्यये हेतुः। विभागः अस्ति इति यं व्यवहारं वयं कुर्मः तत्र हेतुः कः? विभागः एव हेतुः। संयोगपूर्वकः। विभागः भवितव्यस्य पूर्वं संयोगः भवेदेव। संयोगपूर्वकः द्व्याश्रयश्च। यथा संयोगः उभयत्र भवति विभागः अपि उभयत्र भवति। सोऽपि त्रिविधः। यथा संयोगः त्रिविधः उक्तः विभागः अपि त्रिविधः। अन्यतरकर्मजः उभयकर्मजः विभागजश्च। एतत्तु समानमेव अस्ति। अत्रापि श्येनः पुनः आगतः अस्ति। तत्र प्रथमो यथा श्येनक्रियया श्येनशैलयोर्विभागः। श्येनपक्षी पर्वतस्य उपरि उपविष्टः उड्डीय गतः तदा श्येनक्रियया श्येनशैलयोर्विभागः जातः एव विभागः जातः। द्वितीयोऽपि तथा मल्लयोर्विभागः। मल्लौ उभौ दूरे यदा उपविष्टौ भवतः संयोगानन्तरं विभागः जातः। तृतीयोऽपि तथा हस्ततरुविभागात् कायतरुविभागः। हस्तस्य वृक्षस्य विभागात् शरीरस्य वृक्षस्य विभागः इति विभागनिरूपणं कृतम्। तदनन्तरं परत्व अपरत्वे। परत्वं किञ्चित् उक्तमासीत् पूर्वम् इदानीं पुनः निरूपयति। परत्व अपरत्वे परापरव्यवहारकारणे अयं परः अयम् अपरः इति
व्यवहारस्य यत् कारणमस्ति तत् परत्वम् अपरत्वं च ते द्विविधे दिक्कृते कालकृते च परत्वम् अपरत्वं द्विविधम् दिक्कृतं परत्वम् अपरत्वं कालकृतं परत्वम् अपरत्वं च तत्र दिक्कृतयोः उत्पत्तिः कथ्यते एकस्यां दिशि अवस्थितयोः पिण्डयोः इदमस्मात् सन्निकृष्टम् इति बुद्ध्या अनुगृहीतेन दिक्पिण्डसंयोगेन अपरत्वं सन्निकृष्टे जायते विप्रकृष्टबुद्ध्या तु परत्वं विप्रकृष्टे जन्यते सन्निकर्षस्तु पिण्डस्य द्रष्टुः शरीर अपेक्षया संयुक्त अल्पीयस्तु तद्भूयस्तु विप्रकर्षः अत्र विषयः सरलः एव अस्ति किञ्चित् पदानि अधिकानि यत्र योजितानि तावदेव परत्वम् अपरत्वं च दिक्कृतं कालकृतं च इति तत्र दिक्कृतयोः उत्पत्तिः कथ्यते इति वदति नाम उभौ जनौ स्तः एकः जनः समीपे अस्ति अन्यः जनः दूरे अस्ति तदा व्यवहारः तथा क्रियते अयं परः अस्ति अयम् अपरः अस्ति इति व्यवहारः तावदेव तत्र तावानेव अर्थः एतद् यत् परत्वम् अपरत्वम् अस्ति तद् दिक्कृतम् एकः मम समीपे स्थितवान् अस्ति अन्यः दूरे स्थितवान् अस्ति अतः दिशः द्वारा वयं परत्वम् अपरत्वं वदामः तदेव सः निरूपयति एकस्यां दिशि अवस्थितयोः पिण्डयोः एकस्यां दिशि द्वौ स्तः इदमस्मात् सन्निकृष्टम् इति बुद्ध्या अनुगृहीतेन कश्चन अस्माकं समीपे अस्ति अयम् अस्माकं सन्निकृष्टः इति अस्माकं बुद्धिः जायते बुद्ध्या अनुगृहीतेन दिक्पिण्डसंयोगेन तस्याः दिशः तस्याः व्यक्तेश्च संयोगः अस्ति अतः अपरत्वं सन्निकृष्टे जायते सः यदा जनः अस्माकं समीपे भवति अयम् अस्माकम् अपरः इति अस्माकं बुद्धिः जायते विप्रकृष्टबुद्ध्या तु सः दूरे यदा अस्ति तदा वयं विप्रकृष्टबुद्धिः अस्माकं जायते सः दूरे अस्ति विप्रकृष्टबुद्ध्या तु परत्वं सः अस्मत्तः परः इति अस्माकं व्यवहारः भवति तर्हि सन्निकर्षः विप्रकर्षः कः इत्युक्ते सन्निकर्षस्तु पिण्डस्य द्रष्टुः शरीर अपेक्षया संयुक्तसंयोग अल्पीयस्त्वम् सन्निकर्षः नाम कीदृशः इत्युक्ते यः पिण्डस्य द्रष्टा भवति वस्तुनः द्रष्टा भवति तस्य शरीर अपेक्षया संयुक्तसंयोग अल्पीयस्त्वम् सः बहु समीपे भवति चेत् तदेव स एव सन्निकर्षः इत्युच्यते तद्भूयस्त्वं यदि तादृशसंयुक्तसंयोगः सर्वं दूरे अस्ति तद्भूयस्त्वं विप्रकर्षः सन्निकर्षः विप्रकर्षः इति विरुद्धपदम् अयमेव एतदेव दिक्कृतं परत्वम् अपरत्वं च कालकृतं परत्वम् अपरत्वम् इदानीं निरूपयति कालकृतयोस्तु परत्व अपरत्वयोः उत्पत्तिः कथ्यते अनियत दिगवस्थितयोः युवस्थविरपिण्डयोः अयमस्माद् अल्पतरः कालसम्बद्धः इत्यपेक्षाबुद्ध्यनुगृहीतेन कालपिण्डसंयोगेन यूनि अपरत्वम् अयमस्मात् प्रचुरकालेन सम्बद्धः इति धिया स्थविरे परत्वम् एतदपि बहु सरलमस्ति द्वौ स्तः जनौ एकः युवा अस्ति अन्यः वृद्धः अस्ति वृद्धेन महान् कालः अतीतः अस्ति जीवने यूना न्यूनः कालः अतीतः अस्ति अतः वयं किं वदामः वृद्धमुद्दिश्य अयं परः इति वदामः युवा अस्ति तमुद्दिश्य किं वदामः अयम् अपरः इति वदामः एतद् यत् परत्वम् अपरत्वम् अस्ति एतत् कालकृतं कालकृतयोस्तु परत्व अपरत्वयोः उत्पत्तिः कथ्यते कथम् उत्पत्तिः तेषां परत्व अपरत्वयोः अनियतदिगवस्थितयोः कोऽपि वृद्धः अन्यत्र अस्ति अयं युवा अन्यत्र अस्ति अनियतदिशि स्थितमस्ति ताभ्यां स्थितयोः युवस्थविरपिण्डयोः युवा अपि अस्ति स्थविरः वृद्धः अपि अस्ति पिण्डयोः शरीरयोः अयमस्माद् अल्पतरकालसम्बद्धः
इति अपेक्षाबुद्धिः अस्माकम् अस्ति। यः युवा अस्ति सः अल्पतरकालसम्बद्धः, इतोपि युवा अस्ति इति वयं वदामः। अनुगृहीतेन कालपिण्डसंयोगेन, कालस्य संयोगः अस्ति तस्यां व्यक्तौ, तयोः संयोगेन यूनि अपरत्वं, तं युवानम् उद्दिश्य वयम् अपरः इति व्यवहारं कुर्मः। तस्मिन् यूनि अपरत्वम् अस्ति। तथैव अयम् अस्मात् प्रचुरकालेन सम्बद्धः इति अस्माकं बुद्धिः भवति। अयं वृद्धः बहुकालम् एषः जीवनं कृतवान् इति प्रचुरकालेन सम्बद्धं यदस्ति इति धिया स्थविरे परत्वम्। अतः वृद्धमुद्दिश्य अयं परः इति व्यवहारं वयं कुर्मः इति कालकृतं परत्वम् अपरत्वं च इति नैयायिकानां सिद्धान्तः। गुरुत्वम्, एतत् गुरुत्वं वयं सर्वे जानीमः। बहवः विज्ञानिनः वैद्याः सर्वे अस्माकं गणे सन्ति, सर्वे बहु जानन्ति एतद्विषये। गुरुत्वं, गुरुत्वाकर्षणम् इति प्रसिद्धमेव अस्ति। वयं सर्वे अस्माकं देशे बहवः एवं चिन्तितवन्तः, न्यूटन् महोदयः एव गुरुत्वाकर्षणस्य प्रवर्तकः इति। किन्तु अस्माकं शास्त्रेषु बहु पूर्वमेव गुरुत्वं निरूपितमस्ति। गुरुत्वम् आद्यपतन असमवायिकारणम्, आद्यपतनस्य यद् असमवायिकारणमस्ति तद् गुरुत्वम्। सेवफलं वृक्षे आसीत्, तत् पतितं, तेन गुरुत्वाकर्षणम् अवगतमिति कथां वयं श्रुतवन्तः एव। तादृशस्य पतनस्य यद् असमवायिकारणमस्ति तदेव गुरुत्वम्। गुरुत्वं कुत्र अस्ति? पृथिव्याम् अस्ति, जले अस्ति। यथा उक्तं, संयोगवेगप्रयत्नाभावे सति गुरुत्वम् इति वैशेषिकसूत्रम् अत्र उदाहरति। प्रथमं यत् पतनमस्ति कस्यापि वस्तुनः, तादृशपतनस्य यत् असमवायिकारणं तदेव गुरुत्वं, नाम भारः इति वक्तुं शक्नुमः। तथैव द्रवत्वमपि निरूपयति। द्रवत्वम् आद्यस्यन्दन असमवायिकारणम्। द्रवपदार्थः इति कथं वयं वदामः? तत् प्रवहति। आद्यस्यन्दनं यत् प्रवाहः भवति, तस्य प्रवाहस्य यद् असमवायिकारणमस्ति तदेव द्रवत्वम्। भूतेजो जलवृत्ति, पृथिवी तेजः जलम्, एतेषु त्रिषु अस्ति। भूतेजसोः, भूमौ नाम पृथिव्यां तेजसि च नैमित्तिकं द्रवत्वम्। घृतादिसुवर्णयोः अग्निसंयोगात् द्रवत्वम् उत्पद्यते। पृथिवीविषये तेजसविषये च घृतं वा सुवर्णं वा यदा अग्नौ वयं अग्नेः संयोगं कारयामः तदा द्रवत्वम् उत्पद्यते। तत् नैसर्गिकं न, जले तु नैसर्गिकमेव इति द्रवत्वनिरूपणं कृतं। स्नेहः निरूपणीयः अस्ति, अग्रिमकक्षायां पश्यामः। मङ्गलश्लोकेन उपसंहरामः। बालोऽपि यो न्यायेन ये प्रवेशम् अल्पेन वाञ्छत्यलसश्रुतेन संक्षिप्य युक्त्यन्विततर्कभाषा प्रकाश्यते तस्य कृते वयेष। सर्वेभ्यः धन्यवादाः। शुभदिनम्।